संवर्णः तन्नो भवद्वर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुद्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः श्यामः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तशीर्षाध्यायः सकलौ यदः सकलौ ब्रह्मवत्ससं अतादृशगुंहिताय उपनिषदं व्याख्यास्यामः पञ्चस्वदीकरणेषु अधिलोकमधिज्योतिषमधिप्रजमध्यात्मं तामगासगुंहिता इत्यासक्ष्यते अतादिलोकं पृथिवीपूर्वरूपं गौरुत्तररूपम् आकाशसन्धिः वायुसन्तानम् इत्यदिलोकम् अतादिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्तानम् इत्यदिज्योतिषम् अतादिविद्याम् आचार्यपूर्वरूपम् अन्ते वायुत्तररूपम् विद्यासन्धिः प्रवचनगुणसन्तानम् इत्यदिविद्याम् अथादिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजनगुणसन्तानम् इत्यदिप्रजम् अथाद्यात्मम् अतराहणपूर्वरूपम् उत्तराहणोत्तररूपम् वाक्सन्धिः जिह्वासन्तानम् इत्यध्यात्मम् इति मामगासगुंहिताः एवमेकामगासगुंहिता व्याख्यातः वेदः सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेन अन्नाद्येन सुवर्ग्येन लोकेन यत्सन्दशादृशो विश्वरूपः छन्दोऽप्यो संसारस्तम्बभूव समेन्द्रो मेधया शृणोतु अमृतस्य देवधारणो भूव्यासं शरीरं मे विदर्शनं जिह्वा मे मधुमत्तमा कर्णाभ्याम्बूरि विश्रुभं ब्रह्मणकोशोऽसि मेधया विहितः सुतं मे गोपाय आवगन्ते तन्वाना कुर्वाणासीरमात्मनः वासागुं हिमभकावस्य नभाने सर्वदा ततो मे श्रियमामः नोसां पृथिवीसह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशोजने तानि स्वाहा तेयान्वस्य दोषानि स्वाहा तद्वावः प्रविधानि स्वाहा समावः प्रविध स्वाहा तस्मै सहस्रभागे निमकागं द्वयमृगे स्वाहा यथा प्रवतायन्ति यथा मासा अगज्जरम् एवं मां ब्रह्मचारिणः दादरायन्त सर्वतः स्वाहा प्रतिवेशोऽसि प्रमावाहि प्रमावत्यक्त्वा भूर्भुवस्सु हरिर्वायेतास्तिस्रो व्याहृतयः तासामुखस्मैतां चतुर्थीं महासमस्य प्रवेदयते महैः तद्ब्रह्म स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुवयत्यन्तरिक्षं सुवरित्यौसौ लोकः मख इत्यादित्यः आदित्येन वाव सर्वे महीयन्ते भूरिति वा
इति वायुः सुवरित्यादित्यः मगैति चन्द्रमाः चन्द्रमसा वावसर्वाणि ज्योतिर्विमहीयन्ते भूरिति वारुषः उभैति सामानि सुवरिति यजो पुंसि मगैति ब्रह्म ब्रह्मणा वावसर्वे महीयन्ते भूरिति वैप्राणः उभैत्यभानः सुवरिति व्यानः अभैद्यन्नः अन्नेन वावसर्वे प्राणामहीयन्ते तावा एताश्चतस्रश्चतस्रा चतस्रश्चतस्रो व्याहृतयः तायो वेद स वेद ब्रह्म सर्वेऽस्मै देवा बलिमावहन्ति तयेषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण दादुके तयेतस्तनैवावलम्बते तेन्द्रयोनिः यत्रासौखे सान्तो विवर्तते योऽह्यशीर्षभाले भूरिर्यज्ञो प्रतिष्ठते भुवैति वायो सुवरित्यादित्ये मगैति ब्रह्मणे आप्नोति स्वराज्यम् आप्नोति मनसस्पतिः वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मा प्राणारामं मन आनन्दं शान्तिसमृद्धममृता इति प्राचीनयोग्योपास्म पृथिव्यन्तरिक्षं ज्योतिषो वान्तर्विधाः अग्निवायुवादित्यचन्द्रमानक्षत्राणि आवौषधयो वनस्पतय आकाश आत्मा विद्यति भूतम् अदाध्यात्मम् प्राणो व्यानो बाणो दानः समानः चक्षुश्रोत्रं मनो वाङ्गज तत्सर्वमाहुं सर्गप्रावास्ति मध्या एतदति विशाय ऋषिरवोचत् पान्तं वायितवं सर्व पान्तेनैव पाङ्कग्गस्पृणोतीति ओमिति ब्रह्म ओमितीदहं सर्वम् ओमित्येतदनुकृत्यं मम आप्यो याश्रावयन्ति ओमिति सामानि गायन्ति ओहुं सोमिति शस्त्राणि समुत्सन्ति ओमिद्यवर्ज्यप्रतिगृह्णं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौधि ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नाः ब्रह्मोपाप्नमानीति ब्रह्मैवोपाप्नोति उदञ्च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपस्य स्वाध्याय प्रवचने च तमस्य स्वाध्याय प्रवचने च समस्य स्वाध्याय प्रवचने च अग्नेयस्य स्वाध्याय प्रवचने च अग्निहोत्रस्य स्वाध्याय अनिदयस्य स्वाध्याय प्रवचने च मानुषञ्च स्वाध्याय प्रजातः स्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रजातिस्य स्वाध्याय सत्यमिति सत्यवताराधीनः तवैति तवोदित्यपौरुषिष्टिः स्वाध्याय प्रवचने ये वेति नामो मोग्गल्यः तद्वितवस्तद्वितवः अहं वृक्षच्छरेरिव कीर्तिवृक्षङ्गिरेरिव ऊर्ध्वपवित्रो वादिनीव स्वमृतमस्मि द्रविणगुंसवत्ससं सुमेधामृतोक्षितः इति कृतम्भोर्मेधानुवचनं वेदमनुचाचार्यवन्दे वासिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायां मा प्रमदः आचार्याय प्रियं धर्माभिरुच्य प्रजातन्त्रं मास्येत्सि सत्यान्न प्रवदितव्यं धर्मान्न प्रवदितव्यं कुशलान्न प्रवदितव्यं बोध्यैन प्रवदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रवदितव्यं देवकृतकार्याभ्यान्न प्रवदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव
यान्यनवत्सानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकपुंसु सरितानि तानि तयोपास्यानि नो इतराणि एके सापश्रेया पुंसो ब्राह्मणाः तेषां त्वया धनेन प्रस्वदितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं प्रिया देयं प्रिया देयं संविदा देयम् अत यदि ते गमनविचिकित्सा भास्यात् एतत्र ब्राह्मणाः सम्भर्तिनः युक्ता आयुक्ताः अलुष्या धर्मकामास्युः यथा ते तत्रवर्तेरन् तथा तत्रवर्तेराः अदाव्याव्यावेषु एतत्र ब्राह्मणाः सम्भर्तिनः युक्ता एष उपदेशः एष वेदोपनिषद् एतदनुवाचकम् एवं वासितव्यम् एवं दैवस्वाक्षम् चन्नो मित्रसंवर्णः तन्नो भवद्वज्रमान् चन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं रुदमवादिशं सत्यमवादिशं तन्मावेत् तद्वक्तारमावेत् आवेत् वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः हरिः ओम् यस्य स्मृत्या समामोद्य तपो यज्ञं क्रियायुषे न्यूनं सम्पूर्णतां यातु सत्यो वन्दे नमस्तुतं इति विद्या तपो योनिविष्णुरीड्यः वाग्यज्ञेनार्चितो देवः मे जनार्दनः श्रीजनार्दनप्रियतां वेदाक्षराणि यावन्ति पठितानि दुर्गादिभिः तावन्ति हरिनामानि कीर्तितानि न संशयः वेदमेव यतेन्द्रियं यदा कालमनन्देन नखयया भूपरं धर्ममोऽन्यमुच्यते प्रायश्चित्तानुशेषाणि तव कर्मात्मकानि वै यानि शेषामदेहाये आवेद्येभ्येर्मुदीरयेत् आवेद्येभ्येर्जगतो न भूनमाप्यायकायुपकमानः यदान्तो तुल्यो महिगोत्रानुजासि भूयिष्ठवायो अवदेश्याम ब्रह्मपुरावादिमदन्नो मागासीः ॐ शान्ति